ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात प्रसारणे भवतां सर्वेषां स्वागतम् अभिनन्दनमस्ति। भवन्तः सर्वेपि साम्प्रतं योगाभ्यासस्य ऊर्जया अन्ताराष्ट्रिय योग दिवसस्य स्मृतिभिश्च आसिक्ताः स्युः। समयेऽस्मिन् जून मासस्य 21 तिथौ देशस्य विश्वस्य च कोटिशो जनैः अन्ताराष्ट्रिय योग दिवसायोजने सहभागो निर्व्यूढः। भवद्भिः स्मृतं भवेत् यत् 10 वर्षपूर्वम् अस्यारम्भः जातः। साम्प्रतं 10 वर्षेषु एषा परम्परा पूर्वतः भव्यतरा सञ्जाता अस्ति। एषः अस्यापि सङ्केतः यत् अधिकाधिकाः जनाः स्वीये दैनन्दिनजीवने योगाभ्यासं स्वीकुर्वन्ति। समयेऽस्मिन् अस्माभिः योगदिवसस्य अनेकानि भव्यचित्राणि अवलोकितानि। विशाखापत्तनं समुद्रतटे 300,000 जनैः सम्भूय योगाचरणं विहितम्। विशाखापत्तनमतः एव अन्यमेकम् अदृष्टपूर्वं दृश्यं सम्मुखमागतम्। यत् 2,000 आदिवासिछात्रैः 8,100 निमेषेषु 8,100 सूर्यनमस्काराः अनुष्ठिताः। कल्पयन्तु यत् तत्र कियदनुशासनं समर्पणं च स्यात्। अस्माकं नौसैन्यपोतेष्वपि योगाभ्यासस्य भव्यं प्रदर्शनं दरीदृष्टम्। तेलंगाना राज्ये 300 दिव्यांगमित्रैः सम्भूय योगशिबिरे सहभागः निर्व्यूढः। तैः प्रदर्शितं यत् योगाभ्यासः कथं शक्तिकरणस्य माध्यमं भवितुमर्हति। दिल्लीवासिभिः योगजातं स्वच्छ यमुना संकल्पेन संयोजितं। यमुना तटयोश्च गत्वा योगाभ्यासः आचरितः। जम्मूकश्मीरे चेनाब सेतुः यः विश्वस्य सर्वोन्नतः रेल सेतुरस्ति, तत्रापि जनैः योग विधिः समाचरितः। हिमालयस्य हिमयुक्तेषु शिखरेष्वपि ITBP सैनिकैः योगः आचरितः। तत्र साधना साहसाभ्यां संयोगः परिलक्षितः। गुजरातेऽपि जनैः नूतनेतिहासः विरचितः। वडनगरे 21,120 जनैः सम्भूय भुजङ्गासनं कृत्वा नूतनमेकं कीर्तिमानं विरचितम्। न्यूयॉर्क, लंडन, टोक्यो, पेरिसादिभ्यः विश्वस्य प्रमुखनगरेभ्यः योगसम्बद्धानि चित्राणि समागतानि। प्रत्येकस्मिन् च एकमात्रं वैशिष्ट्यम् आलक्षितं यदस्ति शान्तिः, स्थिरता, सन्तोलनं च। साम्प्रतिकस्य योगदिवसस्य विषयवस्तु अपि अतिविशिष्टम् अवर्तत। योग फॉर वन अर्थ वन हेल्थ, अर्थात् एका पृथ्वी एकं स्वास्थ्यं, तदर्थं योगाभ्यासः इति। अयं केवलं समाघोषः एव नास्ति, अपि तु एका दिशा अस्ति या अस्मान् वसुधैव कुटुम्बकम् इत्यस्य भावेन योजयति। अहं विश्वस्तोऽस्मि यदस्य योगदिवसस्य गरिमा अधिकाधिकान् जनान् योगं स्वीकर्तुं निश्चितरूपेण उत्प्रेरयिष्यति। मम प्रियाः देशवासिनः, यदा कोऽपि जनः तीर्थयात्रायै प्रयाति तदा एकः भावः प्रथमतः तस्य मनसि समुद्भवति यत् आगच्छतु, आह्वानमागतमिति। एष एव भावः अस्माकं धर्मयात्राणाम् आत्मास्ति। एताः यात्राः दैहिकानुशासनस्य, मानसिक निर्मलत्वस्य, पारस्परिकानुरागस्य, भ्रातृत्वभावस्य, ईश्वरेण च सम्बद्धतायाः माध्यमाः भवन्ति। एतैश्च साकम् ईदृशीनां यात्राणाम् अन्योऽपि महत्पक्षः भवति यदेताः धर्मयात्राः सेवाप्रदानस्यापि विशिष्टावसराः भवन्ति। यदापि काचिद् यात्रा आयोज्यते तदा यावन्तः जनाः यात्रायै गच्छन्ति ततोप्यधिकाः जनाः तीर्थयात्रिणां सेवायै प्रवृत्ताः भवन्ति। विविधस्थलेषु अन्नवितरणं, सहभोजनं चायोज्यते। जनाः मार्गपार्श्वे प्रपाः स्थापयन्ति। सेवाभावेनैव चिकित्साशिबिराणि, सौविध्यकेन्द्राणि च व्यवस्थापितानि भवन्ति। अनेके जनाः स्वीयेन अर्थव्ययेन तीर्थयात्रिणां कृते धर्मशालानां, वासस्थानानां च व्यवस्थां कुर्वन्ति। सखायः बहुकालानन्तरं कैलाश मानसरोवर यात्रायाः पुनः शुभारम्भः सञ्जातोऽस्ति। कैलाश मानसरोवर इत्यस्य अर्थः अस्ति भगवतः शिवस्य निवासः इति। हिन्दू, बौद्ध, जैनानां प्रत्येकस्यां परम्परायां कैलाशः आस्था भक्त्योः केन्द्रं स्वीकृतमस्ति। सखायः जुलाई मासस्य 3 दिवसे पवित्रा अमरनाथ यात्रा आरप्स्यते। श्रावणश्च पवित्रमासः अपि कतिपयदिनेष्वेव समारभते।
सद्य एव कतिपय दिन पूर्वम् अस्माभिः भगवतो जगन्नाथस्य रथयात्रापि दृष्टा अस्ति। ओडिशा भवेत्, गुजरातं वा देशस्य अन्यः कोऽपि भागः स्यात्, लक्षशः श्रद्धालवः अस्यां यात्रायां भागं गृह्णन्ति। उत्तरतः दक्षिणं, पूर्वतश्च पश्चिमं यावत् एताः यात्राः एक भारतं श्रेष्ठ भारतम् इति भावस्य प्रतिबिम्बाः वर्तन्ते। यदा वयं श्रद्धाभावेन, समर्पणेन, पूर्णानुशासनेन च स्वीयाः धर्मयात्राः सम्पादयामः तदा तासां सुफलमपि प्राप्नुमः। अहं यात्रासु गच्छद्भ्यः सर्वेभ्यः सौभाग्यवद्भ्यः श्रद्धालुभ्यः शुभकामनाः व्याहरामि। ये जनाः सेवाभावेन एताः यात्राः सफलाः सुरक्षिताश्च कर्तुं प्रवृत्ताः सन्ति तेभ्योऽपि साधुवादान् प्रेषयामि। मम प्रियाः देशवासिनः, अधुनाहं भवद्भ्यः देशस्य एतादृशम् उपलब्धिद्वयं सूचयितुमिच्छामि यद् भवतः गर्वेण आपूरयिष्यति। एतयोः उपलब्ध्योः चर्चां नैकाः वैश्विक संस्थाः अपि कुर्वन्ति। विश्व स्वास्थ्य संघटनेन, अन्ताराष्ट्रिय श्रम संघटनेन च देशस्य एतयोः उपलब्ध्योः प्रभूत प्रशंसा विहिता अस्ति। प्रथमोपलब्धिः अस्माकं स्वास्थ्येन सम्बद्धा अस्ति। भवत्सु बहुभिः ट्रेकोमा इत्याख्यस्य नेत्ररोगस्य विषये श्रुतं स्यात्। रोगः एषः जीवाणुमाध्यमेन प्रसरति। एकस्मिन् समये एषः रोगः देशस्य अनेकेषु भागेषु प्रचलितः अवर्तत। यदि अवधानं नैव क्रियते तदा एतेन रोगेण क्रमशः दृष्टिक्षयोऽपि जायते स्म। अस्माभिः सङ्कल्पः स्वीकृतः यद्वयं ट्रेकोमा रोगस्य मूलोच्छेदं करिष्यामः। अहं च भवन्तं सूचयन् अतीव प्रसन्नोऽस्मि यद् विश्व स्वास्थ्य संघटनेन भारतं ट्रेकोमा मुक्तं घोषितमस्ति। भारतमधुना ट्रेकोमा मुक्तं राष्ट्रं सञ्जातमस्ति। एतद्धि तेषां लक्षशः जनानां परिश्रमस्य फलमस्ति यैः अश्रान्तम् अविरामं च एतद्रोगं विरुध्य संघर्षः आचरितः। एषा सफलता अस्माकम् आरोग्यकर्मिणामस्ति। स्वच्छ भारताभियानेनापि एतस्य उन्मूलने बहु साहाय्यं विहितम्। जल जीवन मिशन इत्यस्य योगदानमपि अस्यां सफलतायां प्रभूतमवर्तत। अद्यत्वे यदा प्रत्येकं गृहे नालिकाद्वारा स्वच्छ जलस्य आपूर्तिः क्रियते तदा एतादृशानां रोगाणां सङ्कटं न्यूनीभूतमस्ति। विश्व स्वास्थ्य संघटनेन अस्यापि पक्षस्य प्रशंसा विहिता अस्ति यद् भारतेन रोगं विरुध्य संघर्षेण सार्धमेव तस्य मूल कारणान्यपि अपाकृतानि सन्ति। सखायः, अद्य भारते अधिकांश जनाः एकस्य अन्यस्य वा सामाजिक संरक्षण सौविध्यस्य लाभं गृह्णन्ति। सद्य एव हि अन्ताराष्ट्रिय श्रम संघटनस्य अतीव महत्वपूर्णं प्रतिवेदनम् आगतमस्ति। प्रतिवेदनेऽस्मिन् उल्लिखितमस्ति यत् भारतस्य प्रतिशतं 64% जनैः एकस्याः अन्यायाः वा सामाजिक संरक्षण योजनायाः लाभः अवश्यमवाप्यते। सामाजिक सुरक्षा हि विश्वस्य बृहत्तमेषु आवारकेषु अन्यतमा अस्ति। अद्य देशस्य प्रायशः 95 कोटि जनाः एकस्याः अन्यायाः वा सामाजिक सुरक्षा योजनायाः लाभं प्राप्नुवन्ति। यदा हि 15,200 वर्षं यावत् केवलं 25 कोटिभ्यः न्यूनतरा जना सर्वकारीयाणां योजनानां लाभं प्राप्नुवन्ति स्म। सखायः, भारतं स्वास्थ्यतः सामाजिक सुरक्षा पर्यन्तं प्रत्येकं क्षेत्रे देशः संतृप्तिभावेन अग्रे सरति। एतद्धि सामाजिक न्यायस्यापि महच्चित्रमस्ति। एताभिः सफलताभिः विश्वासः जागृतोऽस्ति यदनागतः समयः श्रेष्ठतरः भविष्यति। प्रत्येकं च पदे भारतं शक्ततरं भविष्यति। मम प्रियाः देशवासिनः, जनसहभागशक्त्या बृहत्तमानामपि संकटानां सामुख्यं कर्तुं शक्यते। अहं भवद्भ्यः ध्वन्यङ्कनमेकं श्रावयामि येन भवन्तः तस्य संकटस्य आभासं करिष्यन्ति। तत्संकटं कियद् व्यापकमासीत् प्रथमं तत् शृण्वन्तु, अवगच्छन्तु च। सखायः, एषः स्वरः देशस्य पूर्व प्रधानमंत्रिणः श्रीमतः मोरारजी भाई देसाई वर्यस्य अस्ति। आखिर ये जो जुल्म हुआ 2 साल तक, जुल्म तो 5-7 साल से शुरू हो गया था, मगर वो शिखर पर पहुंच गया है 2 साल में जब इमरजेंसी लोगों पर ठोक दी और अमानुषी बर्ताव लोगों के साथ किया गया। लोगों के स्वतंत्रता के हक छीन लिए गए, अखबारों को कोई स्वतंत्रता न रही, न्यायालय बिल्कुल निर्बल बना दिए गए और जिस ढंग से 1 लाख से ज्यादा लोगों को जेल में बंद कर दिए और फिर अपने मनमानी राज की ओर से होती रही, उसकी मिसाल दुनिया के इतिहास में भी मिलना मुश्किल है।
सखायः तेन संक्षेपेण परम अतीव स्पष्टतया आपत्कालस्य विषये वर्णितमस्ति। भवन्तः कल्पयितुं शक्नुवन्ति यत् तत्समयः कीदृशः आसीत्। आपत्कालम् आरोप्यमाणैः न केवलम् अस्माकं संविधानं घातितम्, अपि तु तस्य उद्देश्यं न्यायपालिकापि दासत्वेन स्थापिता आसीत्। तस्मिन् काले जनाः बृहत् प्रमाणेन उत्पीडिताः आसन्। अस्य नैकाः एतादृशाः दृष्टान्ताः सन्ति ये कदापि विस्मर्तुं न शक्यन्ते। जॉर्ज फर्नांडिस वर्यः शृङ्खलासु बद्धः आसीत्। अनेकेभ्यः जनेभ्यः घोरयातनाः प्रदत्ताः। मीसा नियमान्तर्गतं कोऽपि अकारणमेव निगृहीतुं शक्यते स्म। छात्राः प्रताडिताः आसन्। अभिव्यक्ति स्वातन्त्र्यस्यापि दमनं विहितमासीत्। सखायाः तेषु दिनेषु ये सहस्रशः जनाः निगृहीताः तेषु एवमेव अमानवीयम् उत्पीडनं विहितं। परमेतत् भारतीय जनानां सामर्थ्यमस्ति यत् ते न तु नताः नैव च भग्नाः जाताः, अपि च ते लोकतन्त्रेण सह किमपि सामञ्जस्यं नैव स्वीकृतवन्तः। अन्ततः जनशक्तेः विजयः सञ्जातः। आपत्कालः अपाकृतः। तस्य आरोपकाः पराजिताः जाताः। बाबू जगजीवन रामेण विषयेऽस्मिन् स्वीयाः विचाराः अतीव प्रबलतया प्रकाशिताः आसन्। बहनों और भाइयों, पिछला चुनाव नहीं था, भारत की जनता का एक महान अभियान था। उस समय के परिस्थितियों को बदल देने का, तानाशाही के धारा को मोड़ देने का और भारत में प्रजातंत्र के बुनियाद को मजबूत कर देने का। अटलवर्येण अपि तदा स्वीय शैल्यां यदुक्तमासीत् तदपि अस्माभिः अवश्यं श्रोतव्यम्। बहनों और भाइयों, देश में जो कुछ हुआ उसे केवल चुनाव नहीं कह सकते। एक शांतिपूर्ण क्रांति हुई है। लोक शक्ति की लहर ने लोकतंत्र की हत्या करने वालों को इतिहास के कूड़ेदान में फेंक दिया है। सखायः देशे आपत्कालारोपणस्य 50 वर्षाणि केवलं कतिपय दिनपूर्वमेव सञ्जातानि सन्ति। अस्माभिः देशवासिभिः संविधान हत्या दिवसः आचरितः अस्ति। अस्माभिः सर्वदैव ते सर्वे जनाः स्मरणीयाः सन्ति यैः आपत्कालस्य साम्मुख्यं दृढतया कृतमासीत्। एतेन वयं स्वीयं संविधानं शक्ततरं कर्तुं सततं जागरणस्य प्रेरणाम् अवाप्नुमः। मम प्रियाः देशवासिनः, भवन्तः चित्रमेकं कल्पयन्तु। प्रभात सूर्यः पर्वतान् स्पृशति, शनैः शनैः प्रकाशः क्षेत्रेषु प्रसरति। तस्मिन्नेव च प्रकाशे चरणकन्दुकप्रियाणाम् एकं दलमपि अग्रे सरति। शीटिकायाः ध्वनिः भवति। कतिपयेष्वेव क्षणेषु क्रीडाङ्गणं करतलनादैः घोषैश्च ध्वनितं सञ्जायते। प्रत्येकं प्रदानेन लक्षवेधनेन च जनानाम् उत्साहः वर्धमानोऽस्ति। भवन्तः अवश्यं चिन्तयन्तः स्युः यद् एषः कथमः सुन्दर संसारः अस्ति। सखायाः एतत् चित्रम् असमराज्यस्य एकस्य प्रमुखक्षेत्रस्य बोडोलैण्डस्य वास्तुरूपः अस्ति। बोडोलैण्डः अद्य स्वीयेन नूतनरूपेण देशं पुरतः स्थितोऽस्ति। अत्रत्येषु युवसु यादृशी ऊर्जा यद् आत्मविश्वासः चास्ति तत् पादकन्दुकक्षेत्रे सर्वाधिकं दृश्यते। बोडो मंडल क्षेत्रे अद्यत्वे बोडोलैंड CEM चषक स्पर्धाया आयोजनं क्रियते। एतद्धि केवलम् एका स्पर्धा एव नास्ति, ऐक्यभावस्य आशाया चोत्सवः सञ्जातोऽस्ति। 700-300 दलानि, प्रायशः 70,000 क्रीडकाः, तेषु चापि अस्माकं पुत्रीणां महती संख्या भागं गृह्णाति। एषः संख्याङ्कः बोडोलैंड क्षेत्रे महत् परिवर्तनानां गाथां श्रावयति। बोडोलैण्डः इदानीं देशस्य क्रीडामानचित्रे स्वीयां दीप्तिम् अधिकतरं संवर्धयति। सखायः कस्मिंश्चित् काले एतत् स्थलं संघर्षेण एव अभिज्ञायते स्म। तदात्रत्यानां युवजनानां कृते अवसराः सीमिताः आसन्, परं साम्प्रतं तेषां नेत्रेषु नवीनाः स्वप्नाः सन्ति। हृदयेषु आत्मनिर्भरतायाः उत्साहः वर्तते। अत्रत्याः पादकन्दुक क्रीडकाः अधुना उच्चस्तरे प्रसिद्धिं प्राप्नुवन्ति। हालीचरण नार्जारी, दुर्गा बोरो, अपूर्वा नार्जारी, मनबीर बसुमतारी इत्येतानि न केवलं पादकन्दुक क्रीडकानां नामानि, अपि तु एते जनाः तु युवजनेभ्यः प्रेरकत्वेन सन्ति ये बोडोलैण्ड क्षेत्रात् राष्ट्रियमञ्चं यावत् प्राप्तवन्तः।
एतेषु केचन सीमित संसाधनैः अभ्यासं कृतवन्तः, केचन कठिन परिस्थितिषु स्वीय सफलता मार्गान् रचितवन्तः। अथ साम्प्रतं देशस्य अनेके बालाः एतान् क्रीडकान् एव आदर्शरूपेण मत्वा स्वीय स्वप्नान् पश्यन्ति। सखायः, यदि अस्माभिः स्वीय सामर्थ्यं विस्तारणीयमस्ति तदा सर्वप्रथमं स्वीय शारीर सौष्ठवं स्वास्थ्यं च सुतराम् अवधेयमस्ति। सखायः, शरीर सौष्ठवार्थं स्थूलतां च नियन्त्रयितुं मम वक्तव्यं भवन्तः स्मरन्ति वा? भोजने तैलस्य प्रतिशतं 10 अपचितिं कुरुत, स्थूलतायाः नियन्त्रणं कुरुतः। यदा भवन्तः स्वस्था भविष्यन्ति तदा जीवने अधिकं यशः प्राप्स्यन्ति। मम प्रियाः देशवासिनः, अस्माकं भारतं यथा स्वीयाभ्यः क्षेत्र भाषा संस्कृति संबद्धाभ्यः विविधताभ्यः प्रसिद्धम् अस्ति, तथैव कला शिल्प कौशल संबद्धाः विविधता अपि अस्माकं देशस्य विशेषताः सन्ति। भवन्तः यत्किमपि क्षेत्रं गमिष्यन्ति तस्य क्षेत्रस्य विशिष्ट स्थानीय वस्तूनां विषये ज्ञास्यन्ति। वयं मन की बात कार्यक्रमे एतेषां विशिष्टोत्पादानां विषये बहुशः चर्चां कुर्मः। एतादृशः एव विशिष्टः उत्पादः अस्ति मेघालय राज्यस्य एरी सिल्क इत्येषः वस्त्रविशेषः। एतस्मै कतिपयदिवसेभ्यः पूर्वम् एव भौगोलिक संकेताङ्कनम् अर्थात् GI टैग इत्येतत् प्रदत्तम्। एरी सिल्क इत्येतत् कौशेयं मेघालय राज्यस्य रिक्थरूपेण अस्ति। राज्यस्य जनजातयः विशेषरूपेण खासी समाजस्य जनाः अस्य संरक्षणं कृतवन्तः, अथ स्वीय कौशलेन समृद्धमपि कृतवन्तः। अस्य कौशेयस्य एतादृश्यः विशेषताः सन्ति याः एतत् कौशेयम् अन्यपटेभ्यः विशिष्टं करोति। अस्य सर्वाधिकं वैशिष्ट्यमस्ति अस्य निर्माणपद्धतिः। ये कीटाः अस्य कौशेयस्य निर्माणं कुर्वन्ति तेषां हननं न क्रियते। एतदर्थम् एतत् कौशेयम् अहिंसा कौशेय नाम्ना अपि प्रचलितम्। अद्यत्वे विश्वे एतादृशानाम् उत्पादानाम् आवश्यकता तीव्रगत्या वर्धमाना अस्ति, येषां निर्मितिक्रमे हिंसा न भवेत्, प्रकृत्यां तेभ्यः दुष्प्रभावः न भवेत्। एतदर्थं मेघालय राज्यस्य एरी सिल्क इति कौशेयम् अन्ताराष्ट्रिय विपण्यर्थं समीचीनः उत्पादः अस्ति। अस्य कौशेयस्य एका अपरापि विशेषता अस्ति यत् एतत् शीतर्तौ उष्णतां ददाति अथ ग्रीष्मर्तौ शीतलतां ददाति। एतत् वैशिष्ट्यं विभिन्नस्थलेभ्यः अस्य अनुकूलतां प्रतिपादयति। मेघालय राज्यस्य महिलाः सेल्फ हेल्प ग्रुप इत्येतेषां समूहानां माध्यमेन स्वीयरिक्थं बृहद्रूपेण अग्रे आनयन्ति। अहं मेघालय राज्यस्य जनेभ्यः एरी सिल्क इत्येतस्मै कौशेयाय GI टैग इत्येतस्य प्राप्तिम् आलक्ष्य शुभकामनाः प्रयच्छामि। अहं भवतः सर्वान् अपि आह्वयामि, भवन्तः अपि एरी सिल्क निर्मितानां वस्त्राणाम् अवश्यमेव उपयोगं कुर्वन्तु। सहैव तूल, हैंडलूम, हस्तवेम, हैंडीक्राफ्ट, वोकल फॉर लोकल इत्येतेषामपि सर्वदा अवधानं कुर्वन्तु। ग्राहकाः भारते निर्मितान् उत्पादान् एव यदा क्रेष्यन्ति अथ व्यवसायिनः भारते निर्मितोत्पादानां विक्रयणं करिष्यन्ति तर्हि आत्मनिर्भर भारताभियानं नवोर्जां प्राप्स्यति। मम प्रियाः देशवासिनः, विमेन लेड डेवलपमेंट इत्ययं महिला नेतृत्वे विकासपरः मन्त्रः भारतस्य नूतनं भविष्यं निर्मातुम् उद्यतः अस्ति। अस्माकं मातरः भगिन्यः पुत्रश्च साम्प्रतं न केवलम् आत्मने अपितु सकलाय समाजाय नवदिशायाः निर्माणं कुर्वन्ति। भवन्तः तेलंगाना राज्यस्य भद्राचलं क्षेत्रस्य महिलानां सफलता विषये ज्ञात्वा आनन्दानुभूतिं करिष्यन्ति। एताः महिलाः कदाचित् कृषिक्षेत्रेषु श्रमं कुर्वन्ति स्म, आजीविकायै अहर्निशं परिश्रमं कुर्वन्ति स्म। साम्प्रतं ताः एव महिलाः मिलेट्स् इत्येतैः श्रीअन्नैः बिस्कुट इति सुपिष्टकानां निर्माणं कुर्वन्ति। भद्राद्रि मिलेट मैजिक इत्येतेन नाम्ना प्रसिद्धानि एतानि सुपिष्टकानि हैदराबादतः लण्डन् नगरं प्रति गच्छन्ति। भद्राचलं क्षेत्रस्य एताः महिलाः स्वयंसेवी समूहात् प्रशिक्षणं प्राप्तवत्यः। सखायः एताः महिलाः एकम् अपरम् उत्कृष्टं कार्यम् अकुर्वन्। एताः गिरि सैनिटरी पैड्स इत्येतेषां निर्माणं समारभन्त। केवलं 3 मासेषु 40,000 संख्याकानां मासिक धर्मकाले प्रयुज्यमानानां पैड्स इत्येतेषां निर्माणं कृत्वा समीपवर्ति विद्यालयेभ्यः कार्यालयेभ्यश्च अत्यल्पमूल्येन प्रदत्तवत्यः। मित्राणि, कर्णाटक राज्यस्य कलबुर्गी क्षेत्रस्य महिलानाम् उपलब्धिः अपि उत्कृष्टा अस्ति।
ताभिः यवधान्येन निर्मिताः रोटिकाः विशिष्टत्वेन प्रकीर्तिताः। एताभिः या सहकारी संस्था निर्मिता तस्यां प्रतिदिनं 3,000तः अपि अधिकाः रोटिकाः निर्मीयन्ते। एतासां रोटिकानां सुगन्धः साम्प्रतं ग्रामेषु सीमितः नास्ति। एतस्य विशिष्ट केन्द्रमेकं बेंगलुरु नगरे उद्घाटितम्। ऑनलाइन फूड प्लेटफॉर्म्स इत्यत्र अध्यन्तर्जाल विपणौ अपि रोटिकानां प्रचलनम् अस्ति। कलबुर्गी क्षेत्रस्य रोटिकाः साम्प्रतं महानगराणां महानसं यावत् प्राप्नुवन्ति। अस्य प्रकल्पस्य उत्कृष्टः प्रभावः एतासु महिलासु दृश्यते, यतः तासाम् आयः वृद्धतां गतः अस्ति। मित्राणि, विभिन्न राज्यानाम् एतासु गाथासु वदनानि भिन्नानि, परं समेषां तेजः समानमस्ति। एतत् तेजः अस्ति आत्मविश्वासस्य, आत्मनिर्भरतायाश्च। एतादृशमेव एकं व्यक्तित्वम् अस्ति मध्यप्रदेशस्य सुमा उइके इत्येतस्याः। सुमा महोदयायाः प्रयासः प्रशंसनीयः अस्ति। सा बालाघाट जनपदस्य कटंगी मंडले स्वयंसेवी समूहात् मशरूम इति खाद्यस्य कृषेः पशुपालनस्य च प्रशिक्षणं प्राप्तवती। एतेन प्रशिक्षणेन सा आत्मनिर्भरतायाः मार्गे अग्रे अभिवृद्धा। यदा सुमा उइके महोदयायाः आयः वर्धितः तदा सा स्वीय कार्यक्षेत्रस्य विस्तारम् अकरोत्। सूक्ष्म प्रयासेन आरब्धा एषा प्रकल्प यात्रा साम्प्रतं दीदी कैंटीन, थर्मल थेरेपी सेंटर प्रभृति केन्द्राणि यावत् प्राप्ता अस्ति। देशस्य विभिन्न क्षेत्रेभ्यः एतादृश्यः नैकाः महिलाः आत्मनः देशस्य च भाग्यं परिवर्तयन्ति इति। मम प्रियाः देशवासिनः, विगतेषु दिवसेषु वियतनाम देशस्य जनाः मह्यं विभिन्नैः माध्यमैः सन्देशान् प्रेषितवन्तः। एतेषां सन्देशानां प्रत्येकं पङ्क्तौ श्रद्धा, आत्मीयता च आसीत्। तेषां भावनाः मनसः स्पर्शं कुर्वन्ति स्म। ते जनाः भगवतः बुद्धस्य पवित्रावशेषाणां रेलिक्स इत्येतेषां दर्शनं कारयितुं भारतदेशं प्रति आभारं प्रकटितवन्तः। तेषां शब्देषु ये भावाः आसन् ते कस्मादपि औपचारिक धन्यवाद ज्ञापनात् श्रेष्ठाः आसन्। मित्राणि, मूलरूपेण भगवतः बुद्धस्य एतेषाम् अवशेषाणाम् अन्वेषणम् आन्ध्रप्रदेशस्य पालनाडु जनपदस्य नागार्जुनकोण्डा स्थाने अभवत्। अस्य स्थानस्य बौद्ध धर्मेण सह दृढतरः सम्बन्धः अस्ति। उक्तमस्ति यत् पुरा अत्र श्रीलंका, चीन प्रभृति देशानां वासिनः समेत्य अतिदूरादपि जनाः आगच्छन्ति स्म। सखायः गतमासे भगवतः बुद्धस्य एते पवित्रावशेषाः भारतात् वियतनाम देशं प्रति प्रेषिताः आसन्। तत्र 9 संख्याकेषु भिन्नस्थानेषु एते अवशेषाः दर्शनार्थं स्थापिताः। भारतस्य एषः पदक्षेपः वियतनाम देशेन राष्ट्रिय उत्सवरूपेण आचरितः। अपि भवन्तः कल्पनां कर्तुं शक्नुवन्ति यत् 10 कोटि जनसंख्यात्मकस्य वियतनाम देशस्य 1.5 कोटितः अपि अधिकसंख्याकाः जनाः भगवतः बुद्धस्य पवित्रावशेषाणां दर्शनं कृतवन्तः। सामाजिक अन्तर्जालपटले यानि चित्राणि, चलचित्राणि च मया दृष्टानि, तेभ्यः एषा अनुभूतिः अभवत् यत् श्रद्धायाः कापि सीमा न भवति। वृष्टि भवेत्, घर्मः वा, जनाः होराभ्यः पङ्क्तिषु प्रतीक्षाम् अकुर्वन्। बालाः, वृद्धाः, दिव्याङ्गजनाश्च सर्वे श्रद्धाभावेन आप्लाविताः आसन्। वियतनाम देशस्य राष्ट्रपतिः, उपप्रधानमन्त्री, वरिष्ठमन्त्रिणश्च सर्वे दर्शनं कृतवन्तः। एतां पवित्रां यात्राम् आधृत्य श्रद्धा भक्तिभावः तादृशः आसीत्। वियतनाम देशस्य प्रशासनेन एषा यात्रा 12 दिवसेभ्यः इतोपि वर्धयितुम् आग्रहः कृतः। स च आग्रहः भारतेन स्वीकृतः। मित्राणि, भगवतः बुद्धस्य विचारेषु तादृशी शक्तिः अस्ति या देशान्, संस्कृतीः, जनान् च एकस्मिन् एव सूत्रे बध्नाति। इतः पूर्वं भगवतः बुद्धस्य पवित्रावशेषाः थाईलैंड, मंगोलिया देशौ प्रति नीताः आसन्। अथ तत्रापि श्रद्धामयः भावः एतादृशः एव आसीत्। भवद्भ्यः मम आग्रहः अस्ति यत् स्वराज्यस्थितानां बौद्धस्थलानां यात्राम् अवश्यमेव भवन्तः कुर्युः। एषः एकः आध्यात्मिकानुभवः भविष्यति। सहैव सांस्कृतिकरिक्थेन सह संयोजनस्य सुन्दरः अवसरः अपि एषः भविष्यति। मम प्रियाः देशवासिनः, एतस्मिन् मासे वयं विश्व पर्यावरण दिवसम् आचरितवन्तः। भवद्भिः प्रेषितान् सहस्रशः सन्देशान् अहं प्राप्तवान्। अनेके स्वीय सहयोगिनां विषये प्रतिपादितवन्तः, यैः एकाकी एव पर्यावरणं संरक्षयितुं कार्यम् आरब्धम्। अनन्तरं च सकलः समाजः तैः सह संयुक्तः जातः। सर्वेषाम् एतत् योगदानम् अस्माकं धरायै दृढशक्तिरूपेण परिवर्तितम्।
पुणे नगरस्य रमेश खरमाले महोदयं तेषां कार्याणि च ज्ञात्वा भवन्तः प्रेरणां प्राप्स्यन्ति। यदा सप्ताहान्ते जना विश्रामं कुर्वन्ति तदा रमेश महोदयः तत्परिवारश्च खननवस्तूनि स्वीकृत्य निर्गच्छन्ति। जानन्ति वा कुत्र? जुन्नर इति क्षेत्रस्य पर्वतान् प्रति। तापः भवेत् उत्तुङ्गता वा, तेषां पदानि अनवरुद्धरूपेण प्रचलन्ति। एते गुल्मान् स्वच्छीकुर्वन्ति, जलम् अवरुद्धुं कुल्यानां खननं कुर्वन्ति, बीजारोपणं च कुर्वन्ति। असौ केवलं मासद्वये 70 संख्याकानां कुल्यानां निर्माणम् अकरोत्। रमेश महोदयः नैकेषां सूक्ष्म सरोवराणां निर्माणम् अकरोत्। नैके वृक्षा अनेन आरोपिताः। असौ ऑक्सीजन पार्क इत्येतस्य उद्यानस्य अपि निर्माणं कार्यन् अस्ति। परिणामः एषः अस्ति यत् साम्प्रतं पक्षिणः अत्र पुनरागच्छन्ति, वन्यजीवाः नवजीवनं च प्राप्नुवन्ति। सखायः पर्यावरणार्थम् एकः विशिष्टः सुन्दरश्च पदक्षेपः गुजरात राज्यस्य अहमदाबाद नगरे दृष्टिं गतः। तत्र नगर निगम द्वारा मिशन फॉर मिलियन ट्रीज इत्याख्यम् अभियानं समारब्धमस्ति। लक्ष्यमस्ति लक्षशः वृक्षाणाम् आरोपणपरम्। एतस्य अभियानस्य विशिष्टः प्रकल्पः अस्ति सिन्दूरवन इत्याख्यम्। एतत् वनं सिन्दूराभियानस्य वीरेभ्यः समर्पितमस्ति। सिन्दूरपादपाः तेषां वीराणां स्मृतौ आरोप्यमाणाः सन्ति ये देशार्थं सर्वस्वं समर्पितवन्तः। अत्र इतोपि एकस्मै अभियानाय गतिः प्रदीयमाना अस्ति। एक पेड़ मां के नाम इत्येतस्य अभियानस्य अन्तर्गतं देशे कोट्यधिकाः वृक्षाः आरोपिताः। भवन्तोऽपि स्वीयग्रामे नगरे वा प्रवर्तमाने एतादृशे अभियाने अवश्यं सहयोगिनः भवन्तु। पादपान् आरोपयन्तु, जलं संरक्षन्तां, वसुधां सेवन्तां। यतोहि यदा वयं प्रकृतिं रक्षामः तदा एव वास्तविकरूपेण स्वकीयां भावी सन्ततिं सुरक्षितां कुर्मः। सखायः महाराष्ट्रस्य एकेन ग्रामेणापि अत्यन्तम् उत्कृष्टम् उदाहरणम् उपस्थापितम्। छत्रपति संभाजीनगर जनपदस्य ग्रामक्षेत्रम् अस्ति पाटोदा इति। कार्बन न्यूट्रल इति ग्रामक्षेत्रं हि एतत्। एतस्मिन् ग्रामे कश्चिद् अपि अवकरं गृहात् बहिः न क्षिपति। प्रत्येकं गृहात् अवकरस्य एकत्रीकरणस्य उचिता व्यवस्था अस्ति। अत्र अशुद्धस्य जलस्य शोधनमपि भवति। संशोधनेन विना कुतश्चित् अपि जलं नद्यां न प्रवाह्यते। अत्र गोमय निर्मितैः उपलैः अन्त्येष्टि संस्कारः विधीयते। ततश्च प्राप्तेन भस्म प्रयोगेण दिवंगतस्य नाम्ना पादपारोपणं क्रियते। एतस्मिन् ग्रामे स्वच्छता अपि दर्शनयोग्या भवति। लघुप्रयासः यदा सामूहिक संकल्पत्वेन परिणमते तदा विशिष्टं परिवर्तनं सिद्धं भवति। मम प्रियाः सखायः, एतस्मिन् काले सर्वेषां दृष्टिः अन्ताराष्ट्रिये अंतरिक्ष क्षेत्रे अपि अस्ति। भारतेन तावत् नूतनः इतिहासः रचितः। ह्यः मम वार्ता गणनायकेन शुभांशु शुक्लेन अपि जाता। भवन्तः अपि शुभांशुना सह मम वार्ताम् अवश्यं श्रुतवन्तः स्युः। अधुना शुभांशुः इतोपि कतिपय दिनानि अन्ताराष्ट्रिये अंतरिक्ष क्षेत्रे भविष्यति। वयम् एतस्य अभियानस्य विषये इतोपि चर्चां करिष्यामः, परं मन की बात इति कार्यक्रमस्य अग्रिमे अंके। अधुना समयः अस्ति एतस्मिन् अंके भवतां गमनानुमति स्वीकरणस्य। परं सखायः, गमनक्रमे अहम् एकं विशिष्टं दिनं तत्र भवतः सर्वान् स्मारयितुमिच्छामि। जुलाई मासस्य प्रथमे दिनाङ्के अर्थात् परश्वः वयं महत्वपूर्णयोः लेखा चिकित्सा क्षेत्रयोः कर्मिणां सम्माननं कुर्मः। द्वावपि एतौ समाजस्य तादृशौ स्तम्भभूतौ स्तः यौ अस्माकं जीवनम् उत्कृष्टं कुरुतः। चिकित्सकाः अस्माकं स्वास्थ्यस्य रक्षकाः भवन्ति, अथ चार्टर्ड अकाउंटेंट इति लेखाकाराः आर्थिक जीवनस्य मार्गदर्शकाः भवन्ति। मतपक्षतया सर्वेभ्यः चिकित्सकेभ्यः लेखाकारेभ्यश्च अनन्ताः शुभकामनाः। सखायः, भवतां परामर्शाणाम् अहं प्रतीक्षां करोमि। मन की बात कार्यक्रमस्य अग्रिमः अंकः भवताम् एव परामर्शैः इतोपि समृद्धं भविष्यति। पुनः मेलनं भविष्यति नूतन संवादैः, नवप्रेरणाभिः, अथ च देशवासिनां नूतनोपलब्धिभिः सह। बहुशः धन्यवादः। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।